श्री गुप्त कुलदेवी सिद्धरक्षा कवचम्। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरं। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरं। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरुजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरुजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरुजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहू मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहू मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरुजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरुजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरुजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपाकुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपाकुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपाकुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरुजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरुजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरुजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम् पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम् पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहू मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहू मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहू मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहू मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहू मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपाकुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपाकुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपाकुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे। नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता। मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरु जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरं पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपाकुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरु जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरं पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपाकुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरु जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरं पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपाकुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा। मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरोजानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटीमध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। कुलदेवी महाशक्तिः गुप्तरूपेण संस्थिता मम देहे मम प्राणे नित्यं रक्षतु सर्वदा। शीर्षे मे कुलमाता च ललाटे च स्थिता सदा। नेत्रयोर्भ्रुकुटी मध्ये पातु मां शक्तिरव्यया। कर्णयोर्मे रहस्यज्ञा वाणीं पातु सदा शुभां। कण्ठदेशे तथा हृदये रक्षां कुर्यात् कुलाम्बिका। बाहु मे वीर्यसंयुक्ते करयोः कर्मसिद्धये। उदरे कुलसंरक्ष्या नाभौ शक्तिः प्रतिष्ठिता। कट्यां गुह्यप्रदेशे च पातु मां कुलदैवतम्। ऊरो जानु तथा जङ्घे गुप्तशक्तिर्निरन्तरम्। पादयोर्मार्गरक्षा च दिशः पातु कुलाम्बिका। अन्तर्बहिश्च मां नित्यम् आवृत्य परिरक्षतु। दृष्टादृष्टभयाद्घोरात् क्लेशात् शत्रुचिन्तनात् मौनरूपा कुलशक्तिः रक्षां कुर्यात् सदा मम। न वक्तव्या न दर्श्या च न प्रकाश्या कदाचन। गुप्ते गुप्ततमा देवी मां रक्षतु पदे पदे। कुलपरम्परा संस्था कुलधर्मपरायणा मम सर्वस्वरूपेण रक्षां कुर्यात् कुलेश्वरी। श्रीगुप्तकुलदेवी सिद्धरक्षा कवचं श्रीकुलदेव्यार्पणमस्तु।